व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्धते एतस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य विचारः चलति। साम्प्रतं ठाजादावूर्ध्वं द्वितीयादचः शेवल सुपरि विशाल वरुणार्यमादीनां तृतीयात् अल्पे ह्रस्वे कुटी शमीशुण्डाभ्योरः एतेषां सूत्राणां विवेचनं भवति। तत्र ठाजादावूर्ध्वं द्वितीयादचः इति सूत्रस्य काशिका ग्रन्थे कीदृशः विचारः इति पूर्वदिने कथितः सः विचारः अद्य भाष्यदृष्ट्या वयं विचारयामः। भाष्यकारः अत्र ठाजादावूर्ध्वं द्वितीयादचः इति सूत्रे व्याचक्षाणः इति सूत्रं चतुर्थात् इति पदं दत्तवान् पूर्वं। वस्तुतः श्लोकवार्तिकं वर्तते। चतुर्था लोपः पूर्वपदस् तत्र चतुर्था धनजादौ च लोपः पूर्वपदस्य च वर्णा ल इलस्य च तत् अप्रत्यये तथैवेष्टः उवर्णा ल इलस्य च। एवं पुनः शृण्वन्तु। चतुर्था धनजादौ च लोपः पूर्वपदस्य च अप्रत्यये तथैवेष्टः वर्णा ल इलस्य च इति श्लोकवार्तिकमस्ति। अत्रैव व्याख्यानं वर्तते। एतत् श्लोकवार्तिकं केषाञ्चित् पूर्वाचार्याणां वर्तते, न तु भाष्यकारस्य न तु वार्तिककारस्य। अतः अत्र एतद्विषये इमां कारिकां व्याचक्षाणः भाष्यकारः वदति पूर्वं चतुर्थात् इति। एतत् पद्यं पंचभागेषु विभज्य व्याख्यातं वर्तते। तो पूर्वं चतुर्थात् इति पदं वर्तते। चतुर्थात् लोपः वक्तव्यः बृहस्पतिदत्तकः बृहस्पतिकः प्रजापतिदत्तकः प्रजापतिकः। चतुर्थात् लोप वक्तव्यः अर्थात् चतुर्थात् अचः परम यद् वर्तते तस्य लोपो वक्तव्यः। यथा अत्र बृहस्पतिदत्तकः इति शब्दः वर्तते। अत्र बृहस्पतिदत्तकः इत्युक्ते अत्र पूर्वं किं भवति यत् अत्र बृहस्पतिदत्तकः इति शब्दे अत्र किं जातमस्ति यत् यतोहि एतत् सूत्रस्य विषये पूर्वदिने विवेचितमासीत् यत् एतत् सूत्रम् अस्मिन् प्रकरणे यः ठः अजादिश्च
प्रत्ययः तस्मिन् परतः प्रकृते द्वितीयादचः ऊर्ध्वं यत् शब्दस्वरूपं तस्य लोपः भवति। तत्र लोपकार्यं विदधाति। किन्तु एषा या कारिका वर्तते तत् भिन्नतया पृथक् भवति। अर्थात अजादौ प्रत्यय परे यत्र अनेके शब्दाः वर्तन्ते तत्र चतुर्थात् अवशिष्टः चतुर्थात् ऊर्ध्वम् अर्थात चतुर्थात् दचः ऊर्ध्वं यद् वर्तते तस्य लोपः भवति। बृहस्पति दत्तकः इत्यत्र सप्त अजवर्णाः वर्तन्ते। चतुर्थः अजवर्णः भवति बृहस्पति इत्यत्र तिघटकः इकारः। तस्य अनन्तरं दत्तक इति भागः लुप्यते अनेन सूत्रेण। तेन बृहस्पतिका दत्त इति लुप्यते। तत्र क इति प्रत्ययः। तो बृहस्पति दत्त इत्यत्र बृहस्पति दत्तः बृहस्पतिना दत्तः इति बृहस्पति दत्तः तत्रापि अत्र कुत्सिते अर्थे अत्र कर्म प्रत्ययः बृहस्पति दत्तकः इति भवति। अत्र पक्षे चतुर्थात् ऊर्ध्वभागस्य लोपः तर्हि दत्त इत्यस्य लोपः भवति। तेन बृहस्पति दत्तकः बृहस्पतिकः इति रूपद्वयं सिद्ध्यति। एवं प्रजापति दत्तकः इत्यत्रापि दत्त इति भागस्य लोपे सति प्रजापति दत्तकः प्रजापतिकः इति भवति। एवं तु अजादौ प्रत्यय परे एतस्य विषये तमुक्तं वर्तते। अनजादौ च किं भवति? द्वितीयादचः ऊर्ध्वं तत्र लोप्यते। यथा अनजादौ च लोपः वक्तव्यः, द्वितीयादचः लोपः वक्तव्यः। यथा देवदत्तः कुत्सितः देवदत्तः इति देवदत्तकः देवकः इत्यपि भवति। यदा अत्र द्वितीयादचः ऊर्ध्वभागस्य लोपः तदा देवकः इति भवति। यदा न लोपः तदा देवदत्तकः इति भवति। एवं यज्ञदत्तकः यज्ञकः इत्येवम् अत्र द्वितीयादचः ऊर्ध्वस्य लोपः भवति। अग्रे तावत् उच्यते लोपः पूर्वपदस्य च लोपो वक्तव्यः। यथा देवेन दत्तः देवदत्तः कुत्सितः देवदत्तः इति देवदत्तकः। अत्र पूर्वपदस्य लोपः भवति, देव इत्यस्य लोपः भवति। तेन दत्तकः एवं यज्ञदत्तकः दत्तकः इति एवं रूपेण एतस्य स्वरूपं सिद्ध्यति। एवं एतादृशं स्वरूपं तु प्रत्यय परे अत्र प्रतिपादितम्। अधुना उच्यते अप्रत्यये तथैव इष्टः। यदा न कश्चन प्रत्ययः केवलं संज्ञात्वेन सह शब्दः उच्चार्यते देवदत्तः इति यज्ञदत्तः इति तत्रापि पूर्वपदस्य लोपः भवति पक्षे। तेन देवदत्तः इति प्रयोगः भवति, दत्तः इत्यपि प्रयोगः भवति, यज्ञदत्तः इत्यपि प्रयोगः भवति, दत्तः इत्यपि प्रयोगः भवति। लोके तथा दृश्यते। यस्य देवनाथः इति कदाचित् देव इत्युच्यते, कदाचित् नाथ इत्युच्यते। लोके साम्प्रतमपि तथा दृश्यते। यद्यपि शास्त्रस्य तत्र स्वरूपं तथा नास्ति लोकविषये व्यवहारविषये, किन्तु प्रयोगः तथा इष्टः वर्तते। लोके तथा जनाः तत्र तादृशं प्रयोगं कुर्वन्ति। अग्रे तावत् वर्तते वर्णात् ल इलस्य च। वर्णात् इलस्य च लोपः वक्तव्यः। तो वर्णात् ल इलस्य च किं तात्पर्यं वर्तते? अत्र ल इलस्य च इत्युक्ते ल इति लोपस्य संज्ञा पूर्वाचार्य मते। पूर्वाचार्याः अर्थात पाणिनिपूर्वाचार्याः इत्युच्यते। ते लोप इत्यस्य केचन ल इति व्यवहारं कुर्वन्ति स्म। अतः लोप इत्यस्य ल इति संज्ञा पूर्वाचार्याणां मते आसीत्। अतः अत्र उवर्णात् इलस्य
लोपः वक्तव्यः इत्यर्थः। तो उवर्णात् इलस्य, इल इत्युक्ते किम्? इल इति शब्दस्य किं तात्पर्यं वर्तते? तदा उच्यते इल इति या संज्ञा वर्तते सा अत्र आदेः परस्य इति अत्र इकारस्य लोपः भवति। अत्र लोप इत्युक्ते ला इत्युक्तम्। इलस्य इत्यत्र आदेः परस्य इति तत्र अर्थः भवति इलस्य च इत्यस्य। अर्थात् इलस्य च अर्थात् आदेः परस्य च आदेर्लोपः भवति। यथा अत्र भानुदत्तकः, अत्र भानु इति उकारः, तत्र उकारात् ऊर्ध्वं यद् वर्तते तस्य लोपः भवति। तेन तत्र कुत्सितः भानुदत्तः इति भानुदत्तकः इति भवति, भानुलः इति भवति। अर्थात् इल अत्र भवति, तत्र आदेर्लोपः भवति, तल्ल इति अवशिष्यते, तेन भानुलः इति भवति। एवं वसुदत्तकः, वसुदत्त इति शब्दः, तत्र कुत्सितः वसुदत्तः इत्युक्ते अत्र क प्रत्ययः भवति, वसुदत्तकः भवति। अनेन तत्र वार्तिकवाक्येन अत्र इल इति भवति, तत्र दत्त इत्यस्य लोपः भवति। इल इति भवतस्य इलः इत्यापि इकारस्य आदिभूतस्य इकारस्य लोपः भवति, केवलं ल अवशिष्यते, तेन वसुलः इति भवति। एतस्य व्याख्यानमपि कैयटः करोति। उवर्णात् लोपस्य ल इति पूर्वाचार संज्ञा, तत्र आदेः परस्य इति इकार लोपः भवति, ल केवलम् अवशिष्यते इलस्य इत्यत्र। लोपः पूर्वपदस्य च अजाद्यनजादिसाधारणं सर्वमपि यत्र गृह्यते। चकारेण उत्तरपदस्य संग्रह्य, अतः उत्तरपदस्य लोपः भवति। इलस्य अर्थात् उत्तरपदस्य लोपः भवति। अर्थात् उवर्णात् उत्तरपदस्य लोपः भवति, इल च प्रत्ययः भवति, तत्रापि इकारस्य लोपः भवति। विकल्पेनैव एतानि कार्याणि सिद्ध्यन्ति। अग्रे तावत् प्रश्नः भवति, ठजादा ऊर्ध्वं द्वितीयादचः इति सूत्रे ठः ग्रहणस्य किं प्रयोजनं वर्तते? किमत्र ठः इति गृहीतं वर्तते? न इके कृते अजादौ इत्येव सिद्धं, ठाजादौ ऊर्ध्वम् इति लिखितम् अस्ति। तत्र ठ इत्यस्थाने इक् इति आदेशः भवति, तर्हि स्वयमेव तस्य अजादित्वं सिद्ध्यति। पुनः किमर्थम् अत्र ठ ग्रहणं कृतं वर्तते? अत्र प्रश्नः। न इके कृते अजादौ इत्येव सिद्धं, तदा उच्यते यत् ठ ग्रहणम् उकः द्वितीयत्वे क विधानार्थम्। ठ ग्रहणमत्र कृतं वर्तते, किमर्थम्? उकः द्वितीयत्वे क विधिः यथा स्यात्। उकः इत्यर्थ उगन्तः यः शब्दः वर्तते, यथा वायुदत्तः, पितृदत्तः। अत्र उक् इति प्रत्याहारे उ रि लृ एते त्रयः गृह्यन्ते। तो वायुदत्तः इत्यत्र उकारः, पितृदत्तः इत्यत्र ऋकारः वर्तते। अतएव उच्यते अत्र ठ ग्रहणं क्रियते उकः द्वितीयत्वे क विधिर् यथा स्यात्। अतः अत्रापि उत्तरपदस्य लोपः भवति, क प्रत्ययः भवति, तेन वायुदत्तकः वायुकः, पितृदत्तकः पितृकः। एतानि उदाहरणानि सिद्ध्यन्ति। अग्रे तावत् वार्तिकं ग्रन्थः भवति, अजादिलक्षणे हि माथितिकादिवत् प्रसंगः। अजादिलक्षणे हि
मथितिकादिवत् प्रसज्येत। मथितिक इत्यस्य किं तात्पर्यम्? यदा मथित इति शब्दः वर्तते, मथितं पण्यम् अस्य इति विग्रहे अत्र ठकि सति माथितिकः इति रूपं जायते। तो एवं अत्रापि तद्वत् कार्यं भवति। तो मथित इत्यत्र किं भवति? अत्र मथित इति शब्दः यदा तद्रूपेण प्रसज्यते तदा यदा तस्य अकारस्य लोपः भवति तदा सः तान्तः भवति। यदा तान्तः भवति तदा तत्र ठ इत्यस्थाने क इति आदेशः भवति, सुस्तान्तात् कः इति सूत्रेण। तर्हि तस्मिन् समये तत्र कार्यं न भवितुमर्हेत्। तदर्थम् अत्र ठ ग्रहणम् अत्र कृतं वर्तते। अतएव अत्र भाष्यकारः कथयति अजादिलक्षणैः माथितिकादिवत् प्रसज्येत तद् यथा मथितं पर्ण्यमस्य माथितिका इति आकार लोपे कृते तान्तात् इति कादेशः न भवति, एवं इहापि न स्यात् एतदर्थमत्र ठ ग्रहणं कृतं वर्तते। काशिकाकारः अपि प्रतिपादयति सन्निपात लक्षण परिभाषया आश्रयणात्। सन्निपात लक्षण निमित्तं तद्विघातस्य इति परिभाषा अत्र युसुतात् कः इति सूत्रेण यः कः भवति तस्य कृते अत्र अयं वर्तते। आकारलोपतान्तात् इति कादेशो न भवति। यदा च देवभान्वादिभ्यष्ठञ् विधीयते तदा एकादेशाभावात् अजादिलक्षण लोपा प्रसंगात् तदर्थमपि ठ ग्रहणम् इति कैयटः एतस्य अपरमपि समाधानं करोति। अर्थात् यदा देवभान्वादिभ्यः ठय विधीयते, तो देवभान्वादिभ्यः यदा ठय विधीयते तदा एकादेशाभावात् तदा तत्र ठ इत्यस्थाने एकादेशः ठक् न भवति। तत्र इगादेश ठस्य का इत्यादि तत्र एकादेशाभावात् अजादिलक्षणा लोपा प्रसंगात् तत्र अजादिलक्षणा लोपः अस्यापि अप्रसंगः तदा अत्र ठ ग्रहणं वर्तते। एतस्य विषये नागेशः अपि कथयति ठ ग्रहणे कृते तत्सामर्थ्यात् इकादेशात् पूर्वमेव लोपः इति भावः एतेन द्वितश्चित्तो सामान्यापेक्ष ज्ञापकत्वेन इकस्य सर्वतः पूर्वं वृत्तिः अतएव शौवस्तिकादि सिद्धिः इति कथनं तत्र परास्तं भवति। तो ज्ञापक सिद्धस्य असर्वात्रिकत्वात् अतः तस्य गणनात्र न कर्तुं शक्यते एवं रूपेण अत्र व्याख्यातवान् नागेशोऽपि। अग्रे तावत् वार्तिकं वर्तते द्वितीयादचो लोपे संध्यक्षर द्वितीयत्वे तदादेर लोपवचनम् इति वार्तिकम्। किं तात्पर्यम् एतस्य? द्वितीयादचः लोपे यदा द्वितीयादचः भागस्य उत्तरभागस्य लोपे तदा संध्यक्षर द्वितीयत्वे तदा द्वितीयः अच् संध्यक्षरः चेत् वर्तते तदा आदेर्लोपः वक्तव्यः। तदा आदेर्लोपः भवति। यथा लहोडः लहिकः कहोडः कहिकः। अत्र लहोड इति शब्दे अत्र द्वितीयः अच् ओकारः भवति एवं कहोड इत्यत्र अत्र ओकारः भवति। अतः अत्र किं जायते? ततः परस्य तदा तत् आदेर्लोपः भवति। आदेर्लोपः कस्य आदेर्लोपः भवति? संध्यक्षरे। तत्र आदेर्लोपः भवति इत्युक्ते लहोडः इत्यत्र अत्र लहोडः कहोडः इत्यत्र आदेर्लोपः भवति इत्युच्यते। तदा
अत्र तस्य संध्याक्षरस्य अत्र किं भवति? अत्र एतस्य तदादेर्लोपः भवति इत्यस्य विषये कैयटः समादधाति संध्याक्षरात् परस्य लोपः प्राप्ते तत् आदेर्लोपवचनम्। अत्र संध्याक्षरात् परस्य लोपः प्राप्नोति द्वितीयादचः इति इत्यादि, किन्तु संध्याक्षरस्य आदेर्लोपः भवति। संध्याक्षरः यः वर्तते तस्य आदेर्लोपः भवति। तदा आदेर्लोपः यदा स्यात् लहोडः इत्यत्र कहोडः इत्यत्र तर्हि ओ इत्यत्र अकारः भवति, तस्य लोपः भवति। एवमेव अत्र कहोडः इत्यत्रापि तथैव तत्र इत्वादिकार्ये सति अत्र लहोडः लहिकः कहोडः एवं तत्र तस्य लोपः भवति। तर्हि उत्तरपदस्य इत्युक्ते अत्र लहोड इत्यत्र ओ होड इति भागस्य लोपः भवति। एवं कहोड इत्यत्र होड इति भागस्य सम्पूर्णस्य लोपः भवति। अत्र ठक् प्रत्यये तस्य इगादेशे लहिकः लहोडः लहिकः कहोडः कहिक इति रूपं भवति। अर्थात् तत्र लहोड इति शब्दः कहोड इति शब्दः। अत्र त्रयः एव अचः सन्ति। तत्र द्वितीयः यः सः ओकारः वर्तते तत् आदिं कृत्वा तद्भागस्य लोपः, अर्थात् लहोड इत्यत्र हो ओड इति भागस्य, कहोड इत्यत्र ओड इति भागस्य लोपः। तत्र ठ प्रत्यये तस्य स्थाने इकादेशे लहोडः लहिकः कहोडः कहिका इत्येवं रूपं सिद्ध्यति। तो इत्थम् एतत् सूत्रस्य व्याख्यानं सम्पद्यते। अग्रे तावत् सूत्रं वर्तते शेवल सुपरि विशाल वरुणार्यमादीनां तृतीयात्। एतत् सूत्रस्य विषये काशिकाकारः वदति यत् अत्र यः शेवल शब्दः, सुपरि शब्दः, विशाल शब्दः, वरुण शब्दः, अर्यमा शब्दः, एतेषां शेवलादीनां मनुष्याणां ठदादौ प्रत्यये परतः तृतीया अचः ऊर्ध्वस्य लोपः भवति। पूर्वं तु द्वितीयात् अचः लोपं कथितवान्। अयं तृतीयादचः ऊर्ध्वस्य लोपः भवति इति कथयति। अतः एतत् सूत्रं यद् वर्तते तत् ठजादा ऊर्ध्वं द्वितीयादचः एतस्य अपवादशास्त्रं वर्तते। अनुकंपितः शेवलदेवदत्तः, अनुकंपितः शेवलदेवदत्तः इत्युच्यमाने अत्र तृतीयः अच भवति शेवल, अत्र ल घटकः आकारः, ततः ऊर्ध्वं दत्त इति शब्दः वर्तते, तस्य लोपः भवति। ठक् प्रत्यये परे तेन शेवलदेवदत्तः शेवलिकः शेवलियः इत्यभवति। शेवलः इति यदा घ प्रत्ययः, तो घ इत्यस्थाने इ इति आदेशः भवति, तत्र शेवलियः यदा इलच् प्रत्ययः भवति तदा विशालिलः इति भवति। एवं वरुण शब्दः अत्र वर्तते तथैव। सुपरिदत्तः, तो सुपरिदत्तः सुपरिकः सुपरियः सुपरिलः तथैव। एवमेव विशालदत्तः इत्यपि वर्तते। तो अनुकंपितः विशालदत्तः इति विशालिकः विशालियः विशालिलः। एवं वरुण शब्दे तथे वरुणदत्तः इत्यत्र अत्रापि दत्त इति भागस्य लोपे वरुणिकः वरुणिलियः
वरुणीयः वरुणिलीलः इति भवति। एवं अर्यमन् शब्दः इति अर्यमदत्तः अत्रापि तथैव वर्तते। तत्रापि तृतीयात् ऊर्ध्वस्य लोपे ठकि सति अर्यमिकः अर्यमीयः अर्यमिलः एते एवं भूतः प्रयोगः साधितः। शेवलादीनां तृतीयादजो लोपः स च अकृत संधिनामेव भवति। यत्र तु अकृत संधि नास्ति तत्र कृत संधि वर्तते तत्र न भवति। यथा शेवलेन्द्रदत्तः सुपर्याशीर्दत्तः अत्र शेवलिकः सुपरिकः इति यथा स्यात् अतः शेवलैकः सुपरिकः इति मा भूत् एतदर्थम् इत्थं कृतं वर्तते। तो एवं एतत् सूत्रस्य व्याख्यानम् अत्र काशिकाकारः विदधाति। भाष्येपि एतस्य विषये सम्यक् विचारः वर्तते। अत्र भाष्यकारः कथयति वरुणादीनां च तृतीयात् स च अकृत संधिनां वरुणादीनां च तृतीयात् लोपः उच्यते किन्तु स च अकृत संधिनां भवति। यथा सुपर्याशीर्दत्तः अत्र किं भवति? अत्र सुपरि आशीर्दत्तः तो सुपरि इति अकृत संधि यदा भवति तो अकृत संध्यावस्थायाम् अत्र सुपरि आशीर्दत्त इति भवति। तेन सुपरि इति तृतीयात् अनन्तरम् आशीर्दत्तः यः भागः तस्य लोपः भवति। तेन सुपरिकः सुपर्यः सुपरिलः इति एवं रूपेण निष्पद्यते। इह षडङ्गुलिः षडिकः इत्यजादि लोपे कृते पद संज्ञा न प्राप्नोति। तर्हि कथं स्यात् अत्र कार्यम्? उच्यते तत्र को दोषः? भवतु नाम अजादि लोपे पद संज्ञा न प्राप्त न भवतु पद संज्ञा, दोषः कः भवति? तदा उच्यते यदा पद संज्ञा भवति तदा झलां जशोन्ति इति सूत्रेण जस्त्वे सति षड् इति भवति। अत्र जस्त्वं न स्यात्। कथं? यतोहि अत्र अजादित्वात् तत्र भवसंज्ञा स्यात्। भवसंज्ञा पदसंज्ञायाः बाधात् अत्र न भविष्यति। अंतर्वर्ति विभक्त्याश्रयायाः तद्धिताश्रयाश्च द्विविधायाः अपि अत्र उह संज्ञा प्राप्ति वर्तते। पदसंज्ञायाः प्राप्ति भवति, भवसंज्ञा प्राप्ति भवति, किन्तु आकाडारादेका संज्ञा इति नियमनात् अत्र एकस्य एकैव संज्ञा भवति, एक संज्ञाधिकारत्वात् तस्य बाधा जायते इति अयं दोषः भवति पदसंज्ञाभावात्। अत्र जस्त्वं न स्यात्। उच्यते षडिके जस्त्वे उक्तम्, अर्थात् उक्तम् अत्र कथं? सिद्धमचः स्थानिवत्वात्। अत्र षडङ्गुलि शब्दे या अंगुलि शब्दस्य यदा अत्र अनेन सूत्रेण लोपः भवति तदा यस्येति चेत् यकार लोपः क्रियते। तस्य स्थानिवत्वात् भवसंज्ञां प्रति अकारान्तत्वमेव तस्य भवति। अतः अंतर्व्यक्त्याश्रया शकारान्तस्य अत्र पदसंज्ञा ततो भिन्नाधिकत्वात् भसंज्ञया पदसंज्ञा अत्र न बाध्यते इति तत् पदसंज्ञा निबन्धनम् अत्र जस्त्वस्य प्रवृत्ति अत्र भवितुमर्हति। या तु स्वादौ पदसंज्ञा इति उच्यते भवान्, सा सैव एकाधिकत्वात् अंगसंज्ञया भवसंज्ञया बाध्यते। अर्थात् यस्याः पदसंज्ञायाः बाधा भवसंज्ञया भवति स च पदसंज्ञा स्वादिष्ठरवस्थान इति सूत्रेण विहिताया वर्तस्य तस्याः बाधा भवति भवसंज्ञया। किन्तु या पदसंज्ञा सुप्तिगन्तं पदम् इत्यनेन भवति तस्य बाधिका भवसंज्ञा न भवितुमर्हति इति तात्पर्यं वर्तते। अत्र अन्तर्वर्तिनी विभक्तिमाश्रित्य षड् इत्यस्य पदसंज्ञा सुप्तिगन्तं पदमिति सूत्रेण भवति तस्य बाधिका भवसंज्ञा नैव जायते इति तात्पर्यं भवति। अतएव अत्र उच्यते कैयटेन यत् अन्तर्वर्ति विभक्त्याश्रया तु शकारस्य पदसंज्ञा
ततो भिन्नावधिकत्वात् भवसंज्ञाया पदसंज्ञाया न बाध्यते, अतः तन्निबंधनजस्तु प्रवृत्ति अत्र भवितुमर्हति। या तु स्वादौ पदसंज्ञा सैव अधिकत्वात् भवसंज्ञाया बाधते, न च तत्पदान्त विधिं प्रति अत्र स्थानिद्भावः भवति। स्थानिवत्व निषेधः न पदान्त निर्वचनी सूत्रेण तस्य निषेधात्वात्। एवं विधि शब्दस्य अत्र यद् ग्रहणं वर्तते तत्र विधि शब्दः स्थानिवदादेशो न पदान्त विधि इत्यत्र सूत्रे भाव साधनस्य तत्र आश्रयं क्रियते, अतः ये पदान्तस्य कस्यचित् अविधेयत्वात् अत्र न दोषः एवं अत्र साधितम्। अग्रे तावत् वार्तिककारः वदति वाचिकादिषु पदवृत्ति प्रतिषेधः वृत्त प्रतिषेधः। वाचिकादिषु पदवृत्तस्य प्रतिषेधो वक्तव्यः। वागाशीर दत्तः वाचिकः। अत्र वाचिकादिषु पदवृत्तस्य प्रतिषेधः अत्र पदवृत्तत्वं न भवति। पदस्य यद् वृत्तं कार्यं तस्य प्रतिषेधः। तद्वृत्त पदवृत्तस्य अर्थात् पदस्य यद् वृत्तं, वृत्तं नाम कार्यम्, अतः पदवृत्तस्य प्रतिषेधः पद संबंधी कार्यस्य प्रतिषेधः इत्यर्थः। तत्कार्यं न भवति इति एतस्य तात्पर्यं जायते। अग्रे तावत् वार्तिकं भवति यः प्रत्याक्षेपस्य निरासं करोति। सिद्धमेकाक्षर पूर्वपदानाम् उत्तरपदलोपवचनात्। एतत् सिद्धं कथं सिद्धं भवति? एकाक्षर पूर्वपदानाम् उत्तरपदस्य लोपः वक्तव्यः। यः यत् पूर्वपदम् एकाक्षरं वर्तते ततः परस्य उत्तरपदस्य लोपः भवति। यथा अत्र वागाशीर दत्तः इति शब्दः वर्तते, तो वागाशीर दत्तः इत्यत्र पूर्वपदम् एकाक्षरं वर्तते वाक् इति, उत्तरपदम् अत्र आशीर्दत्त इति। फलतः अत्र आशीर्दत्त इत्यस्य लोपः भवति, अत्र तेन वाचिका भवति। तदेव उच्यते एकाक्षर सिद्धम एकाक्षर पूर्वपदानाम् उत्तरपदलोपवचनात्। एतत् सिद्धं कथम्? एकाक्षर पूर्वपदानाम् उत्तरस्य लोपः वक्तव्यः भवति। एकाक्षर पूर्वपदस्य सत्त्वे उत्तरपदस्य लोपः भवति। तेन वागाशीरदत्तः इत्यत्र वाचिकः इति प्रयोगः सिद्ध्यते। तर्हि इहापि तर्हि प्राप्नोति षडङ्गुलिः षडिकः इत्यत्र। एतत् समाधानं कथं स्यात्? उच्यते शषष्ठजादिवचनात्। शशः ठजादिवचनात् एतत् सिद्धम्। एतत् शशः यतो हि अत्र ठक् प्रत्ययस्य विधानं भवति, तो शशः ठक् विधानात् ठजादिवचनात् इत्युक्तं वर्तते। शशः ठजादिवचनात् एतत् सिद्धम्। एतस्य व्याख्यानं कुर्वन् अत्र कैयटः कथयति उत्तरपदस्य अजहल समुदायस्य समुदायत्वात् तल्लोपस्य अनजादेशत्वात् अस्थानिवत्वात् तुल्यावधिकतया भसंज्ञया द्विविधात् पदसंज्ञा बाध्यते इति पदनिबंधन कार्यस्य अप्रसंगः। अत्र विचारं विदधन् कैयटः अग्रे कथयति अत्रेदं चोद्यते संज्ञा शब्दैकदेशे लुप्ते संज्ञा स्वरूपस्य अनुपलम्भात् कथम अत्र संज्ञिनः ज्ञानं भवितुमर्हति। न यस्य देवदत्तः इति संज्ञा कृता स देवदत्त शब्दात् दत्त शब्दात् वा प्रतीयते, न वा एकदेशेन समुदायः अनुमीयते। सदेव दत्त शब्दात् देव शब्दात् दत्त शब्दात् वा प्रतीयते, न वा एकदेशेन समुदायः अनुमीयते। समुदायः अर्थवाचकः भवति इति कल्पयितुं युक्तम्। उच्चार्यमाणस्य प्रत्यागादि अर्थात् यादृशस्य स्वरूपस्य उच्चारणं भवति तदेव प्रत्यायकं भवति। एवं तर्हि अनुनिष्पन्नत्वात् अवयवानामपि तत्र संज्ञात्वं जायते। तत्र वर्णानाम् अनुनिष्पादिनां
शास्त्रेण अनन्वयात् तेषां साधुत्वं न साधयितुं शक्यते। अतः पदानामेव संज्ञा एकदेशानां साधुत्वम् इष्यते, पदानामेव संज्ञा भवति एकदेशानां साधुत्वम् इष्यते इति लोपविधानद्वारेण तथा अनुगम तत्र स्वीक्रियते। अतएव तत्र उच्यते तुल्यायाम् अनुनिष्पत्तौ देयसो इत्यसाधवः। तुल्यायाम् अनुष्पित्तौ अपि दे इति य इति सो इति, यथा देवदत्ता इति केवलं दे इत्युच्यते, एवं तथैव अत्रापि तो केवलं दे इत्यस्य केवलं या इत्यस्य केवलं सो इत्यस्य असाधुत्वं भवति। नहि अन्वाख्यायते शास्त्रे तेषु दत्तादिवत् स्मृति। अत्र तादृशम् अन्वाख्यानं नास्ति, यथा अत्र देवदत्तस्य कृते दत्त इति प्रयोगः यज्ञदत्तस्य कृते यज्ञदत्त इति केवलं दत्त इति प्रयोगेण ज्ञानं भवति, तथा अत्र लोके न भवति। अयं व्यवहारः लोके दृश्यते। यत् समुदाय संज्ञात्वे तदेकदेशः प्रयुज्यते तत्र समुदायस्य मुख्यं संज्ञात्वम् अवयवानां तु अनुनिष्पन्नत्वं तत्र तादृशं स्वरूपं न प्राप्नोति इत्यर्थः। एथम् अत्र एतस्य व्याख्यानम् अत्र कृतवान् भाष्यकारः। अग्रे तावत् सूत्रं वर्तते अल्पे ह्रस्वे इति सूत्रद्वयं सहैव अत्र व्याख्यातं भगवता भाष्यकारेण। अत्र कैयटग्रन्थः कीदृशः अनयोः सूत्रयोः उपरि तावत् पूर्वं विचारयामः। अल्पे इति सूत्रविषये अत्र काशिकाकारः वदति परिमाणापचये अल्पशब्दः प्रकृति विशेषणं चैतत्। परिमाणापचये अल्पशब्दस्य शक्ति वर्तते, प्रकृति विशेषणम् एतद् वर्तते। अल्पत्व विशिष्टे अर्थे वर्तमानात् प्रातिपदिकात् यथा विहितं प्रत्ययः भवति इति सूत्रार्थः। यथा अल्पं तैलं तैलकम्, तो अल्पं तैलम् इति विग्रहे तत् तैल शब्दात् अत्र क प्रत्ययस्य विधानं भवति, तेन तैलकम् इति भवति। एवं अल्पं घृतं घृतकम्, अल्पं सर्वं सर्वकम्, अल्पं विश्वं विश्वकम्, अल्पैः ऊर्ध्वम् इति उच्चकैः, नीचैरूर्ध्वम् इति नीचकैः। एवं अल्पं पचति इति पचतकी, अल्पं जल्पति इति जल्पतकी, एवं रूपेण एते प्रयोगाः भवन्ति। अत्र अल्प इति सूत्रेण प्रत्ययविधाने सति इत्थं काशिकाकारः अल्प इति सूत्रं व्याख्याति। एवं ह्रस्व इति सूत्रं व्याख्याति। स कथयति ह्रस्वत्व विशिष्टे अर्थे वर्तमानात् प्रातिपदिकात् यथा विहितं प्रत्ययः भवति, यथा दीर्घ प्रतियोगी ह्रस्वः, यथा अत्र ह्रस्वो वृक्षो मूलकः। तो ह्रस्वः वृक्षः मूलकः, अत्र ह्रस्वस्य विधानस्य स्वरूपं वर्तते। तो एवं एतस्य विषये व्याख्यानं जातं काशिका दृष्ट्या। प्रयोगः अत्र ह्रस्वो वृक्षः वृक्षकः, ह्रस्वः प्लक्षः प्लक्षकः, ह्रस्वः स्तम्भः स्तम्भकः इति प्रयोगः अत्र दर्शिताः वर्तन्ते काशिका ग्रन्थे। भाष्यकारः अत्र किं विचारयति? भाष्यपङ्क्तिरस्ति अत्र किमर्थम् इमौ उभौ अर्थौ निर्दिश्येते न यत् अल्पम् एवं किमर्थम् अत्र इमौ उभौ अर्थौ निर्दिश्येते प्रश्नः भवति। एतौ भाष्यकारः अत्र विचारयति, अर्थात् अल्पे इति ह्रस्वो इति एतौ अर्थौ प्रातिपदिकयोः कथं निर्दिश्यते? न यत् अल्पं ह्रस्वम् अपि तत् भवति, यच्च ह्रस्वम् अल्पम् अपि तत् भवति। अत्र कीदृशं समाधानम् अपेक्षितमस्ति? यत् अल्पं
ह्रस्वं न वर्तते तद्भवति अथवा यच्च अल्पं ह्रस्वं भवति तद्भवति इति विषये अत्र जिज्ञासा उत्थापिता वर्तते, कथं न भवति। भाष्यकारः समादधाति न एतयोः आवश्यकः समावेशः, अर्थात एषः समावेशः तत्र आवश्यकः नास्ति। अल्पं घृतम् अल्पं तैलम् इत्युच्यते, न कश्चित् ह्रस्वं घृतं ह्रस्वं तैलम् इति न भवति। एवमेव ह्रस्वः पटः ह्रस्वः शाटकः इत्युच्यते, अल्पः पटः एवं नोच्यते। तो अल्पं घृतम् अल्पं तैलम् इत्युच्यते, ह्रस्वं घृतं ह्रस्वं तैलम् इति न उच्यते। एवं ह्रस्वः पटः ह्रस्वः शाटकः इत्युच्यते, अल्पः पटः अल्पः शाटकः इत्युच्य न उच्यते। तो यस्य शब्दस्य यस्मिन् अर्थ विधाने संगति भवति तस्य शब्दस्य तत्रैव प्रयोगः भवति, सर्वत्र न भवितुमर्हति। अतः तथा विचार्य एव कार्यं कर्तुं शक्यते। अग्रे तावत् सूत्रं वर्तते कुटी शमी शुण्डाभ्यो रः। कुटी शमी शुण्डा इत्येते शब्दाः अत्र कश्चित् आचार्य तत्र एवं क्षम्यतां तत्र कुटी शमी शुण्डाभ्यो रः इति सूत्रविषये पूर्वं काशिका दृष्टा वयं विचारयामः। काशिकाकारः किं वदति? काशिकाकारः वदति अत्र ह्रस्वे इत्येव अर्थे अत्र कुटी शब्दात् शमी शब्दात् शुण्डा शब्दात् अत्र ह्रस्वार्थे द्योत्ये रः प्रत्ययः भवति इति सूत्रार्थः। तेन ह्रस्वा कुटी कुटीरः ह्रस्वा शमी शमीरः ह्रस्वा शुण्डा तत्र शुण्डारः इति रूपेण अत्र भवति। संज्ञाग्रहणम् अत्र नानुवर्तते, सामान्येन विधानं भवति। तो कुटी शमी शुण्डाभ्यः ह्रस्वार्थे द्योत्ये तत्र प्रत्ययः भवति। एतत् सूत्रं क प्रत्ययस्य अपवादः भवति। तेन ह्रस्वा कुटी कुटीरः ह्रस्वा शमी शमीरः ह्रस्वा शुण्डा शुण्डारः इति भवति। स्वार्थिकत्वे पुल्लिङ्गता भवति, लोकश्रयात् तु लिङ्गः अपि तथैव कुर्वति। तो इत्थम् एतस्य सूत्रस्य व्याख्यानम् अत्र कृतं वर्तते। तेन एतस्य प्रयोगाः अत्र कथिताः सन्ति। ह्रस्वा कुटी कुटीरः एवमेव। तो इत्थम् अत्र एतस्य सूत्रस्य व्याख्यानम् अत्र कैयट काशिका दृष्ट्या अत्र जातं। ह्रस्वा कुटी कुटीरः शमीरः शुण्डारः स्वार्थिकत्वे पुल्लिङ्गता भवति। कथं? तत्र लोकदृष्ट्या तादृश प्रयोगस्य सत्त्वात्। इत्थं वयम् अत्र एतस्य सूत्रविषये व्याख्यानं ज्ञातवन्तः काशिका दृष्ट्या। अधुना भाष्यदृष्ट्या वयं विचारयामः। भाष्ये एतस्य कीदृशं विवेचनमस्ति। भाष्यकारः एतद्विषये कथयति यत् कुटी शमी शुण्डाभ्यः प्रत्ययसंयोगेन पुंवद्वचनं, प्रत्ययसंयोगेन अत्र पुंस्त्वं भवति। प्रत्ययसंयोगेन पुंवद्भावः अत्र वक्तव्यः। अर्थात् यदा कुटी शब्दः स्त्रीलिङ्गः, यदा र प्रत्ययः भवति तो र प्रत्ययः सहैव अत्र पुल्लिङ्गत्वं भवति। तेन तत्र कुटीरः इति पुल्लिङ्गः, एवं शमी इत्यत्र शमीरसु पुल्लिङ्गः, शुण्डारः इत्यत्र शुण्डशब्दः अपि तत्र पुल्लिङ्गः भवति। एवं अत्र विचारः अत्र कृतः वर्तते। अत्र प्रश्नः भवति यत् भवान् कथयति पुंवद्भावः वक्तव्यः, कुटः कुटीरः शमी शमीरः शुण्डा शुण्डारः, किन्तु किं कारणम् अत्र न सिद्ध्यति? उच्यते स्वार्थिकोऽयं, स्वार्थिकाश्च प्रकृततः लिङ्गवचनानि वर्तन्ते। अयं र प्रत्ययः स्वार्थिकः वर्तते।
तो स्वार्थिकाः ये प्रत्ययाः भवन्ति यत्र तत्र प्रकृतेः यानि लिङ्गानि वचनानि च तानि भवन्ति तदेव प्राप्नुयात्। अत्र तु प्रत्यये सति यत्र पुल्लिङ्गता भवति तत् कथम् इति विषये उच्यते उक्तं वा। यथा एतस्य विषये विचारः कृतः वर्तते। स्वार्थिकाः अतिवर्तन्तेऽपि लिङ्गवचनानि, अर्थात् स्वार्थिकाः ये प्रत्ययाः तत्र लिङ्गवचनानि परिवर्तन्ते अपि न केवलं भवन्ति। इत्थम् अग्रे तावत् अत्र विचारः भवति यत् उक्तं वा किमुक्तं स्वार्थिकाः अतिवर्तन्ते लिङ्गवचनानि, स्वार्थिकाः प्रत्ययाः लिङ्गवचनानां तत्र अतिक्रमणमपि कुर्वन्ति। अतएव अत्र तादृशं स्वरूपं जातम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।